धर्मपरायण चैनल में आपका स्वागत है। सनातन धर्म में तुलसी को पूजनीय माना जाता है। जिस घर के आंगन में तुलसी होती है वहाँ कभी कोई कष्ट नहीं आता है। माँ तुलसी के नाम के उच्चारण मात्र से भगवान विष्णु प्रसन्न हो जाते हैं और तुलसी में जल चढ़ाने से घर में सुख समृद्धि आती है तथा शोक व्याधि आदि से छुटकारा मिलता है। आज के वीडियो में हम लोग पुंडरीक कृत तुलसी स्तोत्र को पहले हिंदी में सुनेंगे, फिर संस्कृत में सुनेंगे। इससे भगवान विष्णु और माँ तुलसी दोनों का ही आशीर्वाद मिलता है। तुलसी स्तोत्रम। हे जगजननी, हे विष्णु के प्रिय वल्लभे, आपको नमस्कार है। आपसे ही शक्ति पाकर ब्रह्मा आदि देवता विश्व का सृजन, पालन तथा संहार करने में समर्थ होते हैं। हे कल्याणमयी तुलसी, आपको नमस्कार है। हे सौभाग्यशालिनी विष्णु प्रिय, आपको नमस्कार है। हे मोक्षदायिनी देवी, आपको नमस्कार है। हे संपत्ति देने वाली देवी, आपको नमस्कार है। भगवती तुलसी समस्त आपदाओं से नित्य मेरी रक्षा करें। इनका संकीर्तन अथवा स्मरण करने पर ये देवी तुलसी मनुष्य को पवित्र कर देती है। प्रकाशमान विग्रह वाली भगवती तुलसी को मैं मस्तक झुकाकर प्रणाम करता हूँ, जिनका दर्शन करके पातकी मनुष्य सभी पापों से मुक्त हो जाते हैं। तुलसी के द्वारा यह संपूर्ण चराचर जगत रक्षित है। पापी मनुष्यों के द्वारा इनका दर्शन मात्र कर लेने से ये भगवती उनके पापों का नाश कर देती है। हे तुलसी, आपको नमस्कार है, जिन्हें श्रद्धापूर्वक हाथ जोड़कर नमस्कार करने मात्र से कलयुग में सभी स्त्रियां, वैश्य तथा अन्य लोग समस्त सुख प्राप्त कर लेते हैं। इस पृथ्वी तल पर तुलसी से बढ़कर अन्य कोई देवता नहीं है, जिनके द्वारा यह जगत उसी भांति पवित्र कर दिया गया है जैसे भगवान विष्णु के प्रति अनुराग भाव से कोई वैष्णव पवित्र हो जाता है। इस कलयुग में भगवान विष्णु के सिर पर अर्पित किया गया तुलसी दल मनुष्य के श्रेष्ठ मस्तक पर सभी प्रकार के कल्याण साधन प्रतिष्ठित कर देता है। समस्त देवगण तुलसी में निवास करते हैं, अतः लोक में मनुष्य को सभी देवताओं की पूजा करने के साथ ही तुलसी की भी आराधना करनी चाहिए। हे सब कुछ जानने वाली तुलसी, आपको नमस्कार है। हे विष्णु प्रिय, हे सर्व संपत्ति दायिनी, सभी पापों से मेरी रक्षा कीजिए। पूर्व काल में श्रेष्ठ तुलसी दलों से भगवान विष्णु की नित्य उपासना करते हुए बुद्धिमान पुंडरीक इस स्तोत्र का गान किया करते थे। तुलसी श्री महालक्ष्मी विद्या अविद्या यशस्विनी धर्मया धर्मानना देवी देवी देव मनः प्रिया लक्ष्मी प्रिय सखी देवी ध्यौ भूमि अचला और चला। भगवती तुलसी के इन 16 नामों का संकीर्तन करने वाला मनुष्य विशुद्ध भक्ति प्राप्त करता है और अंत में विष्णु लोक प्राप्त कर लेता है। तुलसी भू महालक्ष्मी पद्मिनी श्री तथा हरिप्रिया, इन नामों से भी आप प्रसिद्ध हैं। लक्ष्मी की सखी, सौभाग्यशालिनी, पापों का नाश करने वाली, पुण्य देने वाली, नारद के द्वारा नमस्कृत तथा नारायण के मन को प्रिय लगने वाली हे तुलसी, आपको नमस्कार है। इस प्रकार श्री पुंडरीक कृत तुलसी स्तोत्र संपूर्ण हुआ। तुलसी स्तोत्रम। जगद्धात्रे नमस्तुभ्यं विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवा सृष्टिस्थित्यन्तकारिणः। नमस्तुलसी कल्याणी नमो विष्णु प्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके। तुलसी पातु मां नित्यं सर्वापदभ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवम्। नमामि शिरसा देवीं तुलसीं विल्लसत्तनुं यां दृष्ट्वा पापिनो मर्त्या मुच्यन्ते। मुच्यन्ते सर्वकिल्बिषात्। तुलस्या रक्षितं सर्वं जगदेतच्चराचरं, या विनिहन्ति पापानि दृष्ट्वा वा पापिभिर्नरैः। नमस्तुलस्यतितरां यस्यै बद्ध्वाञ्जलिं कलौ, कालयन्ते सुखं सर्वं स्त्रियो वैश्यास्तथा परे। तुलस्या नापरं किञ्चिद् दैवतं जगतीतले, यथा पवित्रितो लोको विष्णुसङ्गेन वैष्णवः। तुलस्या पल्लवं विष्णो शिरस्यारोपितं कलौ, आरोपयति सर्वाणि श्रेयांसि वर्मस्तके। तुलस्यां सकला देवा वसन्ति सततं यतः, अस्तामर्चये लोके सर्वान् देवान् समर्चयन्। नमस्तुलसी सर्वज्ञे पुरुषोत्तम वल्लभे, पाहि मां सर्वपापेभ्यः सर्वसमप्तप्रदायिके। इति स्तोत्रं पुरागीतं पुण्डरीकेण धीमता, विष्णुमर्चयता नित्यं शोभनैस्तुलसीदलैः। तुलसीश्रीर्महालक्ष्मीर्विद्या अविद्या यशस्विनी, धर्मया धर्मानना देवी देवी देवमनः प्रिया। लक्ष्मीप्रियसखी देवी ध्योर्भूमिरचलाचला, षोडश एतानि नामानि तुलस्या कीर्तयन्नरः। लभते सुतरां भक्तिम् अन्ते विष्णुपदं लभेत्। तुलसीभूर्महालक्ष्मी पद्मिनी श्रीर्हरिप्रिया। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे, नमस्ते नारदनुते नारायण मनः प्रिये। इति श्रीपुण्डरीककृतं तुलसीस्तोत्रं सम्पूर्णम्।